कृष्ण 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 श्रीकृष्ण कृष्ण कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे श्रीकृष्णकमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तशक्रासिगदाशङ्गाद्युधः देवकीनन्दन श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दः सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनडो नगः नवनीतनवाहरो मुचुकुन्दप्रसादकृत् षोडश सहस्रेशस्त्रिभङ्गी मधुराकृतिः शुकवाहवृत्तांधिर्गोविन्दो योगिनां पतिः वत्सपादहरो नन्दो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमुलार्जुनभञ्जनः उत्तालतालभेत्ता च तमलाश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यः समप्रभः इळाहदिपरञ्ज्योतिर्यादवेन्द्रो यदुद्वहः वनमाली पीतवासाः पारिजातपहारकः गोवर्तना चलोद्धर्ता गोपालसर्वपालकः अजो निरञ्जनः कामजनः काञ्जलोचनः मधुः मधुरा नाथो द्वारका नायको बली वृन्दावनान्तसंसारी तुलसीधामभूषणः शमन्तकमणे अर्ता नरनारायणात्मकः गुब्जागन्धानुलिप्ताङ्गो मायि परमपूरुषः मुष्टिकासुरचाणूर मल्लयुद्धविशारदः संसारवैरिकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णव्यसनकर्षकः शिशुपालचिरचेता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारथो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनाथविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता भर्गिभर्गवतंसकः पार्थसारथिरव्यक्तो गीतामृतमगोदधिः खालीयफणमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशनः नारायणः परब्रह्म फन्नगाशन वाहनः जलक्रीड समासक्त गोपी वस्त्रापहारकः पुण्यश्लोकतीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मक सर्वग्रहरूपी परात्परः एवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तानां गीतं गीतामृतं परं स्तोत्रं कृष्णप्रियतमं श्रुतं तस्मान्मया परं कृष्णनामामृतं नाम परमानन्दकारणम् इति बाधादिदुग्धं परमायुष्यवर्धनं
दानं व्रतं तपस्तीर्थं यत्कृतं इह जन्मनि जपतां शृण्वतां मे तत् कोटिकोटिगुणं भवेत् पुत्रप्रथमपुत्राणामगदीनां गतिप्रदं धनावगं दरिद्राणां जयोच्चूनां जयावगं शिशूनां गोकुलानां च पुष्टिदं पूर्णपुण्यदं बालरोगग्रगादीनां शमनं शान्तिमुक्तिदं तमस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवत्राप्तापत्रयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेधिने इमं मन्त्रं जपन् देवी व्रजं तिष्ठन् दिवानिशि सर्वाग्रहानुग्रहभाक् सर्वप्रियतमो नरः पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमूर्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु हरि ओम् ಹನುಮನೊಡೆಯ ರಾಮವಿಠಲ ಉದ್ಧರಿಸು ಸ್ವಾಮಿ ಉದ್ಧರಿಸು.